ओं कायनाय विदे कन्याकुमारीधीमहे तन्नो दुर्ग प्रचोदयाद ओं दुर्गाये नमः ओं शिवाये नमः ओं महालक्ष्मी नमः ओं महागौर्य नमः ओं चंडिकाये नमः ओं सर्वज्ञाये नमः ओं सर्वलोकेशाये नमः ओं सर्वकफल नमः ओं सर्वतीर्थमयाये नमः ओं पुण्याये नमः ओं देवयोनाये नमः ओं अयोध्या निजायै नमः ॐ भूमिजाय नमः ॐ निर्गुणाय नमः ॐ ॐ आधारशक्त्यै नमः ॐ मनीश्वर्ये नमः ॐ ॐ नमः ॐ निरहङ्कारायै नमः ॐ सर्वगर्वविमर्धिन्ये नमः ॐ सर्वलोकप्रियाय नमः ॐ वान्ये नमः ॐ सर्वविद्यादिदेवतायै नमः ॐ पार्वत्ये नमः ॐ देवमात्रे नमः ॐ मनीषायै नमः ॐ विन्ध्यवासिन्ये नमः ॐ तेजोवत्ये नमः ॐ महामात्रे नमः ॐ कोटिसूर्यसमप्रभाये नमः ॐ देवतायै नमः ॐ वह्निरूपाय नमः ॐ सतेजसे नमः ॐ वर्णरूपिन्ये नमः ॐ गुणाश्रयाये नमः ॐ गुणमध्याये नमः ॐ गुणत्रयविवर्जिताये नमः ॐ कर्मज्ञानप्रदाये नमः ॐ कान्तायै नमः ॐ सर्वसंहारकारिण्ये नमः ॐ धर्मज्ञानायै नमः ॐ धर्मनिष्ठायै नमः ॐ सर्वकर्मविवर्जितायै नमः ॐ कामाक्ष्ये नमः ॐ कामासंहर्त्ये नमः ॐ कामक्रोधविवर्जितायै नमः ॐ शाङ्कर्ये नमः ॐ शाम्भव्ये नमः ॐ शान्ताये नमः ॐ चन्द्रसूर्याज्ञलोचनायै नमः ॐ सुजायै नमः ॐ जयायै नमः ॐ भूमिष्ठायै नमः ॐ जाह्नव्यै नमः ॐ जनपूजितायै नमः ॐ शास्त्रायै नमः ॐ शास्त्रमयायै नमः ॐ नित्यायै नमः ॐ शुभायै नमः ॐ चन्द्रार्थमस्तकायै नमः ॐ भार्त्ये नमः ॐ ब्राह्मर्थ्ये नमः ॐ कल्पायै नमः ॐ ॐकाराल्ये नमः ॐ कृष्णपिङ्गलायै नमः ॐ ब्राह्म्यै नमः ॐ नारायण्यै नमः ॐ रौद्रे नमः ॐ चन्द्रामृतपरिस्रुतायै नमः ॐ ज्येष्ठायै नमः ॐ इन्दिरायै नमः ॐ ॐ महामायायै नमः ॐ जगत्सृष्ट्याधिकारिन्ये नमः ॐ ब्रह्माण्डगोडसंस्थानायै नमः ॐ कामिन्य नमः ॐ कमलालयायै नमः ॐ कात्यायिन्य नमः ॐ कलातीतायै नमः ओं कालहारकारिण्ये नम ओं योगनिष्ठाई नम ओं योगिगम्याय नम ओं तपस्वे नम ओं ज्ञानूपाई नम ओं निराकाराई नम ओं भक्ताभल नम ॐ भूतात्मिकायै नमः ॐ भूतमात्रे नमः ॐ भूतेशायै नमः ॐ भूतधारिन्ये नमः ॐ स्वधानारीमध्यगतायै नमः ॐ ॐ षडाधाराधिवर्धिन्ये नमः ॐ मोहितायै नमः ॐ शुभायै नमः ॐ शुभ्रायै नमः ॐ सूक्ष्मायै नमः ॐ मात्रायै नमः ॐ निरालसायै नमः ॐ निमग्नायै नमः ॐ नीलसङ्काशायै नमः ॐ नित्यानन्दायै नमः ॐ हारायै नमः ॐ पराय नमः ॐ सर्वज्ञानप्रदायै नमः ॐ आनन्दायै नमः ॐ ॐ नमः ॐ दुर्गभरूपिन्ये नमः ॐ सरस्वत्ये नमः ॐ सर्वगतायै नमः ॐ सर्वाभीष्टप्रदायिन्यै नमः ॐ महादुर्गाष्टोत्तरशतनामावली महादुर्गाष्टोत्तरशतनामावलीसमाप्तः